Vende lokatilakam sadvat varta vibhushanam avar priyut saranam prabuddham loka jivanam pranaya pravatte yaga dipanam vande jivana jivana समवर्तताग्रे भूतस्य जातपतिरेक आसीत् सदादार पृथिवीं जामुते मां कस्मै देवाय अविशाविधेम यस्य विष्ठमुपासते प्रशिशं यस्य देवाः यस्य छायामृतं यस्य मृत्युः कस्मै देवाय हविषाविधेम यः प्राणतो निमिषतो महित्वैकयद्राजा जगतो बभूव ययेषे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषाविधेम येमे हिमवल्तो महित्वा यस्य समुद्रम् रतया सहाहुः यस्येमा प्रदिशो यस्य बाहु कस्मै देवाय हविषाविधेम ये रज्जो रुद्रा पृथि
दृढ़ायेन स्वस्तभितं येन नाकः यो अन्तरिक्षेण जसो विमानः कस्मै देवाय हविषा विधेम यं क्रन्दसि अवसातस्तभानि अभ्येक्षे मनसारे जमाने यत्राधिसूर उदितो विभाति कस्मै देवाय हविषा विधेम आपो हयगृहदेर्विश्वमायं गर्भं दधान जनयतेरग्निम् ततो देवानां समावत्तता सुरेख कस्मै देवाय हविषा विधेम यश्चिदापो महिना पर्यवश्यद्दक्षं दधान जनयन्ते यज्ञम् यो देवेष्वधि देव एक आसीत् कस्मै देवाय हविषा विधेम मानो हिंसे जनिताय पृथिव्यायो वादिवम् सत्यधर्मा जजान यश्चापश्चन्द्रा बृहते जजान कस्मै देवाय हविषा विधेम प्रजापदेन त्वदेतान्यो विश्वा जातानि परिता बभूव यत्कामास्ते जुहुमस्तन्नो अस्तु वयम् सदासीर्नो सदासीत्तदानीम् नासीद्रजो नो व्योमा परो यत् किमावरेवः कुहकस्य शरमन्न अम्भः किमासीद्गहनम् गभीरम् न मृत्युरमृदन्दरहिला रात्र्या अह्न आसीत् प्रकेतः आनीतवादग्रस्वदया तदेकम् तस्माद्धान्यन्न परः किञ्चनासा तम आसीत्तमसा गूढमग्रे प्रकेदम् सलिदग सर्वमा इदम् तुच्छेनाभ्यपि संयदासीत् तमसस्तन्महिना जायतैकम् कामस्तदग्रे समवरददाधि मनसूरेदः प्रथमं यदासीत् सदो बन्धुमसति निरविन्दन् हृदि प्रदीष्या कवयो मनीषा तिरश्चीनो विदतो रश्मिरेषाम् अदस्विदासी दुपरिस्विदासीत् प्रेतोधा आसन् महिमानासन् स्वधा अवस्थात् प्रयतिः परस्तात् को अद्धा वेदक इह प्रवोचत् कुत आजाता कुत इयम् विसृष्टिः अर्वाग्देवा अस्य विसर्जनाय अथा को वेदयत आबभूव इयम् विसृष्टिर्यत आबभूव यदि वा दधे यदि वा न यो अस्याध्यक्षः परमे व्योमन् सो अङ्गवेद यदि वा न वेदा हरिः ओ रावृणीमहे धातुयज्ञाय धातुयज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिरमानुषेभ्यः ऊर्ध्वन्निगातु भेषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः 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 ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद स भूमिम् विश्वतो भृत्वा अत्यतिष्ठद्दशाम्बुलम्
पुरुष एवेदक सर्वं यद्भूतं यच्च भव्यं भूतामृतत्वस्येषा नः यदन्नेनातिरोहति एतावानस्य महिमा तदोच्चायाग्रश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्धौ दयित्पुरुषः पादोऽस्येहाभवात्पुनः ततो विश्वं व्यक्रामत शासनानशने अभि तस्माद्विराडजायत विराजो अधिपुरुषः स जातो अत्यरिच्छता पश्चाद्भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वता वसन्तो अस्यासीदाज्यम् भीष्म इदमः शरद्धभिः सप्तास्यासन् परिधयः त्रिसप्त समिधकृताः देवायत्यद्यन्दन्वानाः अवध्नन् पुरुषम् पशुम् तैयज्ञम् बर्हिषि प्रोक्षन् पुरुषम् जातमग्रतः तेन देवामयजन्ता साध्यार्षयश्च ये तस्माद्यज्ञात् सर्वभूतः संहृतम् पृषदाच्यम् पशोकस्ताग्रश्चक्रे वायव्यानो आरण्यान् ग्राम्याश्रये तस्माद्यज्ञात् सर्वभूतः पृचः सामानि जज्ञिरे छन्दागोसि जज्ञिरे तस्मात् रजुस्तस्माद्जायत तस्मादश्वानजायन्ता ये केचो भयादतः गावो हजज्ञिरे तस्मात् तस्माच्चाता अजावयः यत्पुरुषं व्यदधुः कथिताव्यकल्पयन् मुखं किमस्य गौ बाहु कावूरूपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहूराजन्यः कृतः भूरूतदस्य यद्वैश्यः पदव्यागशूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणादिवायुरजायत नाभ्या आसीदन्तरिक्षम् शीर्ष्णोद्यौ समवर्तत पदभ्याम् भूमिर्दिशश्रोत्रात् तथा लोकावकल्पयन् वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णम् तमसस्तु वारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा व्यपदन्यदास्ते दाता पुरस्तात्यमुदा जहार शक्रः प्रविद्वान् प्रदिशश्चतस्रः तमेवम् विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् देहनागम् महिमानः सजन्ते यत्र पूर्वे साध्याः सन्ति देवाः अदिभ्यः सम्भूतः पृथिव्यैरसा च विश्वकर्मणः समवरतताधि तस्य त्वष्टा विदद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णम् तमसः परस्ताद तमेवम् विद्वानमृत इह भवति नान्यः पन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिम् मरीचीनाम् वनमिच्छन्ति वेदसः यो देवेभ्यादपति यो देवानाम् पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये ऋचम् ब्राह्मम् जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवम् ब्राह्मणो विद्यात् तस्य देवाः सन्वशे
श्रीश्रते लक्ष्मीश्चपत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टम् मनिषाणाम् अमुम् मनिषाणाम् सर्वम् मनिषाणाम् ॐ शान्तिः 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 मनसि प्रतिष्ठिता मनो मे वाचि प्रतिष्ठितम् आविराविर्महेरि वेदस्य महाणि स्त श्रुतं मे मा प्रहासीरनेनाधीतेन अहोरात्रां सङ्गतामि कृतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति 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 मित्र शन्वरुण शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पति शन्नो विष्णुरुक्रमः नमो ब्रह्मणि नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि हृतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवांसस्तनुभिः व्यशेम देवहितं यदायु स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः सहनावतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै शान्ति शान्ति शान्तिः द्यौः शान्तिरन्तरिक्षं शान्ति पृथिवी शान्तिराप शान्तिरोषधय शान्तिर्वा
वनस्पतय शांति विश्वे देवा शांतिर्ब्रह्म शांतिः सर्वं शांति शांतिरेव शांतिः सामा शांतिः। पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। शांति शांति शांति। वंदे पुरुषोत्तमम् वंदे Yeah।